Нямай райци, да അന്നപൂർണേശ്വരി സ്തോത്രം ചൊല്ലുന്നത് ഏറ്റവും യോജിച്ചതാണ് അന്ന് അന്നപൂർണേശ്വരി സ്തോത്രം ചൊല്ലുന്നത് ശിവഭഗവാനെ പ്രാർത്ഥിക്കുന്നതും എല്ലാവർക്കും എല്ലാ നന്മകളും നൽകുന്നതാണ് പ്രത്യേകിച്ചും ശ്രീകൃഷ്ണ ഭഗവാൻ്റെ ജനനം ആഘോഷിക്കുന്നതിന് വേണ്ടിയിട്ട് എല്ലാവരും വ്രതമെടുത്തിരിക്കുന്ന അവസരത്തിൽ വിശപ്പും ദാഹവും ക്ഷീണവും ഒന്നും ഉണ്ടാവാതിരിക്കാൻ അന്നപൂർണേശ്വരി ദേവിയെ പ്രാർത്ഥിക്കുന്നത് ഒരുപാട് നന്നായി അപ്പം അന്നപൂർണ അന്നപൂർണേശ്വരി ആകുമ്പോൾ നമ്മൾക്ക് എല്ലാ ഊർജവും നൽകും അന്നപൂർണേശ്വരി അമ്മയുടെ നിത്യാനന്ദഗിരി വരാഭയഗരി എന്നുള്ള കീർത്തനം ചൊല്ലുമ്പോൾ എല്ലാവർക്കും എല്ലാ നന്മകളും നിലനിൽക്കും നിത്യാനന്ദകരി വരാഭയഗരി സൗന്ദര്യ രത്നാകരി निर्दूदाखिलघोरपापनिकरि प्रत्यक्षमाहेश्वरी। माहेश्वरी प्रालेयाजलवंशपावनकरी काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बनकरि माता न पूर्णेश्वरी भिक्षां देहि कृपावलम्बनकरी माता न पूर्णेश्वरी नानारत्नविचित्रभूषणकरी हे माम्बराढम्बरी मुक्ताहर विलम्बमानविलसद्वक्षो काश्मीरागरुवासितरुचिकरि काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बन करि भिक्षां देहि कृपावलम्बन करि योगानन्दकरी धर्मैकनिष्ठाकरी चन्द्रार्कानलभासमानलहरि सर्वैश्वर्यकरी तव फलकरि काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी माता भिक्षां देहि कृपावलम्बनकरि माता कैलासाचलकन्दरालय गौरी उमाशङ्करी कौमारि निघमार्तगोचरकरी ओङ्कार मोक्षद्वारकवाडपाडनकरी, काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बन करि माता न पूर्णेश्वरि भिक्षां देहि कृपावलम्बन करि माता न पूर्णेश्वरि दृश्यादृश्यविभूतवाहनकरी ब्रह्माण्डभाण्डोदरी लीलानाटकसूत्रभेदनकरी विज्ञानदीभाङ्गुरी श्रीविश्वेशमन प्रसादनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि माता न पूर्णेश्वरि भिक्षां देहि कृपावलम्बनकरि माता न पूर्णेश्वरी आ सवर्णनि करि शम्भोऽस्त्रिभावाकरी काश्मीरा विश्वेश्वरी शर्वरी कामाकांशकरि जनोदयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी माता न पूर्णेश्वरी भिक्षां देहि कृपावलम्बनकरि माता न पूर्णेश्वरी उर्वी सर्वजनेश्वरी जयकरी माता कृपासागरी वेणी नीलसमानकुन्दरि नि त्यानधानेश्वरी साक्षान्मोक्षकरि सदाशुभकरि काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बमनकरि माता न पूर्णेश्वरि भिक्षां देहि कृपावलम्बमनकरि माता न पूर्णेश्वरी देवी सर्वविचित्ररत्नरचिता दाक्षायणी सुन्दरी वामा स्वादुभयोधरा प्रियकरी सौभाग्यमाहेश्वरी भक्ताभीष्टगरी सदा शुभकरी काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बनकरि माता न पूर्णेश्वरि भिक्षां देहि कृपावलम्बनकरि माता न पूर्णेश्वरी चन्द्रार्कानलकोडिसदृशी चन्द्राशुबिम्बाधरी चन्द्रार्काग्निसमानकुण्डलधरि सौभाग्यमाहेश्वरी माला पुस्तकपाशसाङ्गुशधरि काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बनकरी माता न पूर्णेश्वरी भिक्षां देहि कृपावलम्बनकरी माता न पूर्णेश्वरी ्राणकरि महाभय गरि मादाकृपासागरि सर्वानन्दकरि सदा शिवकरि विश्वेश्वरि श्रीधरी दक्षा क्रन्दकरि निरामयकरि काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बनकरि माता न पूर्णेश्वरि भिक्षां देहि कृपावलम्बनकरि माता न पूर्णेश्वरि अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती माता मे पार्वती देवी पिता देवो महेश्वरा बान्धवा शिवभक्ता च स्वदेशो भुवनत्रयं स्वदेशो भुवनत्रयम्